श्री परमात्मने नमः अथ द्वादशोऽध्यायः योगः। अर्जुन उवाच एवं सततयुक्ताय भक्ता त्वां पर्युपासते ये चाप्यचरमव्यक्तम् तेषाङ्के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्यमनो ये नित्ययुक्ता उपासते श्रद्धया परयो भेताः ते मे युक्ततमामता ये त्वच्चरमनि शेष्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं तन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहितेरता क्लेशोऽपि कतरस्तेषाम् अव्यक्ता सक्तचेतसाम् अव्यक्ता हि कथिर्दुःखम् देववद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषां महं समुद्धर्ता मृत्युसंसारसागरा भवामि न चिरात् अथ मय्यावेशितचेतसा मय्येव मनः दत्त्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छातुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत् कर्म परमो भव पतत्तमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्याघं ततः कुरु यतात्मवान् श्रेयो ज्ञानमभ्यासात् ज्ञानाद्ज्ञानौ शिष्यते ध्यानात्कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अत्येष्टा सर्वभूतानां मैत्रः करुणयेव च निर्ममो निरहङ्कारः समदुःख सुखक्षमी सन्तुष्टस्तततैर्योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मत्पक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते जयः। हर्षामर्षभयोद्वेगैः मुक्तो यत्स च मे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतौ यतः सर्वारम्भपरित्याधि यो मत्पक्तः मे प्रियः यो न कृति न तेष्टि न शोचति न काङ्क्षति शुभाशुभवर्तिनः